जय श्री कृष्ण। ये तो सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्योनैव योगेन मां ध्यायन्त उपासते तेषामहं समोद्धर्ता मृत्योः संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्ययोपमन आधश्च मयि बुद्धिं निवेशय निवसिष्यसि मय्ययोव अत ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन्नि सिद्धिमवाप्स्यसि।